चतुर्थाध्याये द्वितीयपादे उत्क्रांतिपादे षष्ठम इदं वागादिलयाधिकरणं तानि परे तथा ह्याः विभागो वचनादिति सूत्रद्वयात्मकमिदमधिकरणं पूर्वतन अधिकरणे विशिष्टरूपेण संसार व्यपदेशाधिकरणे प्राणेन्द्रिय सहितस्य जीवस्य तेजसि लयः तेजशब्देन अन्येषां भूतानामपि उपलक्षण विधया ग्रहणम् अतः तेजशब्देन उपलक्षितेषु भूतेषु लयः उपपादितः वाक् मनसि संपद्यते मनः प्राणे प्राणस्तेजसी इति तदनन्तरमस्ति वाक्यं तेजः परस्यां देवतायाम् इति नाम भूतांतर संसृष्टस्य जीवयुक्तस्य तेजसः परस्यां देवतायां लयः वाक् शब्देन अन्येषां इन्द्रियाणां विग्रहणं ज्ञानेन्द्रिय कर्मेन्द्रियाणां मनसि अन्तरिन्द्रिये वृत्तिलयः तादृशस्य तस्य मनसः प्राणेऽपि पुनः वृत्तिलयः एव प्रोक्तः स च प्राणः तेजसि वृत्तिलयं प्राप्नोति इति चेत् भूतेषु इत्युक्तम् एतादृशस्य एतस्य जीवसहितस्य भूतजातस्य परस्यां देवतायां लयः इत्युच्यते अयञ्च लयः स्वरूपलयः एव भवेत् खलु इति दृष्ट्या विचिकित्सायाः आरम्भः इह तेजः परस्यां देवतायाम् इति श्रूयमाणे यो भूतान्तरसंसृष्टस्य तेजसः जीवयुक्तस्य चेत् तेजसः प्राणेन्द्रियसहितजीवयुक्तस्य तेजसः इत्यर्थः इन्द्रियादिभिः सहितः प्राणेन च सहितः जीवयुक्तं तेजः एकः तेजः एकमेव न भूतान्तरसंसृष्टं तेजः तादृशस्य अस्य तेजसः परस्यां देवतायां लयः स च लयः किं स्वरूपलयः उत अविभागापत्तिमात्रं विभागः अविभागः अपृथक् सिद्धिमात्रम् इत्यर्थः तत्स्वरूपे लयं प्राप्नोति अथवा केवलम् अविभागापत्तिमात्रम् इति चेत् वृत्तिमात्रम् इत्यर्थः वृत्तिमात्रं भवति चेत् विभागो भवति स्वरूपे लयः इति चेत् पुनर्विभागोऽपि न भवति ऐक्यं प्राप्नोति इत्यर्थः अतः अयं लयः इदं लयः स्वरूपलयरूपो वा अथवा वृत्तिलयरूपो वा अविभागापत्तिमात्रं वा इति संशयः उपादानकारणत्वात् परदेवतायां तस्य स्वरूपलयः इत्येव परिपूर्णस्य प्रपञ्चस्य तु परदेवतारूपः अयं परमपुरुषः तु उपादानकारणम् अतः उपादानकारणे तु अस्य स्वरूपलये एव खलु भवेत् यथा मृदि
घटलयः तथा तन्तौ पटलयः यथा तथा इत्येवं रूपेण पूर्वपक्षे प्राप्ते सिद्धान्तयति अविभागः विभाग अभावः नाम अपृथक् भावः एव नाम वृत्तिलय एव अपृथक् भावापत्तिमात्रम् तथा हि तदेवोपपादयति कथम् एवमेव उच्यते अपृथक् भावापत्तिमात्रमिति इति चेत् विदुषः उत्क्रान्तिवेलायां विद्यासामर्थ्यात् आविर्भूते परे परदेवता परपर्याय भूते परब्रह्मणि विद्वान् उपासकः सद्विद्यानिष्ठः त्रिंशत् विद्यानिष्ठः विद्यासामर्थ्यात् परदेवतायाः स्वरूपसाक्षात्कारः भवति तादृशे परदेवतारूपे परे ब्रह्मणि तानि जीवपरिष्वक्तानि वागादि इन्द्रियाणि भूतानि च पृथग्व्यवहार अनर्हतया सम्पद्यते पृथक् सिद्धिमात्रम् ते जीवसहितः एते सर्वेपि लीनाः न भवन्ति सूक्ष्मरूपतामवाप्य अपृथग्भावतामवाप्नुवन्ति नाम रूपविभागमपि न प्राप्नुवन्ति तथा अविभागापत्तिः भवति तत् कथमुच्यते इति चेत् अनन्तरं सृष्टिरस्ति खलु एवञ्च मोक्षेपि एतेषां एतेषां जीवानां परमपुरुषस्य नित्यकैङ्कर्यं कर्तव्यं चेत् विभागः एव भवेत् अपृथग् रूपेण परमपुरुषेण सहैव एते स्थिताः वदति परे ब्रह्मणि जीवपरिष्वक्तानि वागादीन्द्रियाणि भूतानि च पृथग् व्यवहार अनर्हतया सम्पद्यन्ते एतेषां पृथग् व्यवहारः अपि न भवति नाम नामरूपविभाग अनर्हदशां प्राप्नुवन्ति नामरूपविभाग अनर्हदशा भवति चेत् तदानीं सः लयः इति नार्थः अपृथक् सिद्धिमात्रं तत् लयः इति वक्तुं न शक्यते अतः वदति न तु स्वरूपेण लीयन्ते इत्याह श्रुतिः स्वरूपेण लयः एतेषां नास्ति इति श्रुतिरेव प्रमाणरूपेण उपपादयति अतः अयं न स्वरूपलयः अपि तु अविभागरूपवृत्तिलयः एव तेजः परस्यां देवतायामिति ननु अस्याः सम्पत्तिशब्दानुपलम्भात् कथमेव निर्णीयते इति चेत् अत्र तु श्रुतौ तेजः परस्यां देवतायां भूतेषु लयः इह तेजः परस्यां देवतायाम् इति पूर्वोक्तलयशब्दः एव खलु अत्रापि अनुवर्तते अतः तत् सम्पत्तिः इति नास्ति लयशब्दः एव वर्तते अतः सम्पत्तिशब्दस्यापि अश्रवणात् कथं सम्पत्तिमात्रम् इत्येवं रूपेण निश्चीयते इति कदाचित् सन्देहो भवेत् अतः वक्ति
तेजः परस्यां देवतायां इत्युत्तरवाक्येपीः वाङ् मनसि सम्पद्यते इति पूर्ववाक्यात् सम्पत्तिशब्दानुषङ्गात् वाङ् मनसि सम्पद्यते इत्याकारकं तु वाक्यमस्ति तत्र तु सम्पत्तिरस्ति वृत्तिमात्रमिति तु वर्तते एव स च सम्पत्तिशब्दः अत्रापि अनुषङ्गः क्रियते अतः संसर्गमात्रे वाचकस्य एकस्य सम्पत्तिशब्दस्य अर्थान्तरत्वे प्रमाणाभावाच्च एव निर्णयः सम्पत्तिशब्दः केवलं सम्पत्तिं संयोगं सम्बन्धं वृत्तिमात्रं वदति सम्पत्तिशब्दस्य कथमपि लयः इत्याकारकः अर्थः न भवति लयः इत्याकारकः अर्थः वक्तव्यः चेत् किमपि प्रमाणविशेषः भवेत् योजनाविशेषोपपादनार्थं प्रमाणविशेषादिकम् उपादाय उच्यते चेदङ्गीक्रियते अतः अत्र तद्विषये प्रमाणाभावाच्च यदि सम्पत्तिशब्दस्य अर्थान्तरत्वे संसर्गः इत्याकारक अर्थं विहाय लयः इत्याकारक अर्थ उपपादने किमपि प्रमाणं नास्ति प्रमाणाभावाच्च एवं निर्णयः सम्पत्तिमात्रम् अविभागः अविभागरूपमेव वचनादित्यर्थः एवञ्च सति सुषुप्तिप्रलययोः यथा अन्तर्यामिणा सह सम्पत्त्या सुखदुःखभोग अपगमविश्रामः तथा उत्क्रान्तिवेलायामपि मनःप्रभृतिवत् तस्य वृत्तिलयरूपविश्राम एव सुषुप्तिः एवञ्च प्रलयः एतत् स्थानद्वयम् सुषुप्तौ अन्तर्यामिणा सह सम्बन्धः सम्पत्तिः लये परदेवतया सह सम्पत्तिः सुषुप्तौ अपि एषः जीवः पूर्णरूपेण परमपुरुषे सम्पत्तिं प्राप्नोति विश्रामं प्राप्नोति तदानीं तत्कृते सुखदुःख उपभोगः नास्ति उपभोगविरामः सुखदुःख उपभोग अपगमः भवति सुखदुःख उपभोगो नास्ति अतः विश्रामः स्वप्नावस्थायामपि सुखदुःख उपभोगो वर्तते अतः विश्रामः नास्ति सुषुप्त्यामेव केवलं स्वप्नावस्थातः बहिरागत्य उत्थाय बहिरायाति चेत् विश्रामः न भवति पुनः श्रान्त एव भवति सः निद्रार्थं गतवान् परन्तु निद्रा सम्यक् नाभवत् मध्ये मध्ये विच्छिद्य विच्छिद्य अभवत् विक्षेपो जातः किमपि किमपि चिन्तनं नाम स्वप्नमेव अभवत् तत्कृते अतः तादृशस्वप्नादिना तु सः त्रस्तः एव भवति कदाचित् सुखमयं स्वप्नं चेत् तादृशं सुखमनुभूय आयाति परन्तु विश्रामः न लब्धः अतः सुखदुःख उपभोगविश्रामः सुषुप्त्यवस्थायां भवति सुखदुःख उपभोग अभावः तदानीमेव विश्रामः परमपुरुषे सम्पत्तिं प्राप्य एवं लयसन्दर्भेपि एषः परमपुरुषे सम्पत्तिं प्राप्य विश्रान्तिं प्राप्नोति नाम रूपविभाग अनर्हदश सुषुप्त्यवस्थायामपि नामरूपविभाग अनर्हदश एव खलु वक्ति खलु सुखमहमस्वाप्स्वं नाहमहमवेदिषं न किञ्चिदपि अहमवेदिषं तदपि वक्ति
मैं कहां था, कैसे था, क्या था, कुछ पता नहीं चला। ऐसा पड़ा था, ऐसा सोया हूं। दो दिन तक, एक सप्ताह का उत्सव का पूरा नींद मेरा हो गया। इति वदति खलु तदा। अतः विश्रांतिं प्राप्नोति, संपत्तिं प्राप्नोति, संपन्नः जागृतावस्थायां पुनः विभक्तो भवति। परमपुरुषे संपत्तिं प्राप्नोति लयावस्थायां, पुनः परमपुरुषः एतस् जीव विषयक प्रीत्या अतिशायित प्रीत्या कृपा विशेषेण तदीयं प्रारब्ध कर्मादिकं सकलं पूर्णरूपेण अनुभवेन अपि तत् पूरीकर्त पूर्ण विनाशयितव्यं दूरीकर्तव्यं कथमपि अस्य अस्मै संस्कारः देयः उत्तरोत्तरम् अयं जीवः नेयः इति धिया स्वयमेव बहुभवन संकल्पं कृत्वा विस्तार्य तस्मिन् अन्तर्यामि शक्त्या पूर्णरूपेण प्रविश्य सहैव भूत्वा तस्य जीवस्य पूर्णरूपेण उद्धारार्थम् उत्क्रमणार्थम् सः प्रयत्नशीलः भवति इति तु वयं जानीमः। अतः परमपुरुषः शरीररूपेण अवस्थाय अस्माकं नियन्त्रणमपि करोति। एवं विद्यमानः अयं परमात्मा, अतः तस्मिन् शरीरभूतः अयं जीवः लयावस्थायां परस्यां देवतायां लीनो भवति इति चेत् संपृक्तो भवति इत्यर्थः। अतएव अग्रिमकल्पे पुनः आयाति, अन्यथा आगन्तुं न शक्नोति खलु। अतः स्वरूपैक्येन अपृथक् सिद्धिरूपम् अविभागरूपम् संपत्तिविशेषरूपमेव इदम् वृत्तिविशेषरूपमेव इदम्। अतः सुखदुःख उपभोग अपगमात् अपगम विश्रामः तथा उत्क्रांति वेलायामपि सुख दुःख उपभोग विश्रामो भवति खलु तत्र संपत्त्या निद्राया सुषुप्त्या सुषुप्तौ तथा उत्क्रांति वेलायामपि एवमेव उत्क्रांति वेलायामपि मनः प्रभृतिवत् मनः प्राणे इत्यादि यदुच्यते तद्वत् वृत्तिलय रूप विश्रामः एव अत्रापि एतेषां मनः प्रभृतिवत् वृत्तिलयरूपविश्रायां विश्रामः एव परस्यां देवतायां न तु तत्र स्वरूपलयः स्वरूपलयः इत्यर्थः। अतः अविभागः इत्युक्तं कथं वचनात् वेदवचनात् प्रमाणात् इत्यर्थः। तानि परे तथा ह्यः अविभागो वचनात् इति षष्ठमधिकरणम्।